श्री दत्तात्रय घोरकष्टो धरणस्तोत्र सदरच्या स्तोत्राची रचना श्री परमपूज्य वासुदेवानंद सरस्वती उर्फ महाराज यांनी सन एकोणावीसशे अकरा मध्ये एकविसाव्या चातुर्मासात केली हे स्तोत्र म्हणजे दत्त भक्तांना वासुदेव सरस्वतींनी दिलेली भेट आहे कोणतेही संकट आले असताना या अद्वितीय व प्रभावी स्तोत्राचा पाठ श्रद्धायुक्त अंतकरणाने केला असता संकट दूर होते श्रीपाद श्री वल्लभत्वं सदैव श्री दत्तास्मान् पाहि देवाधिदेव भावग्राह्य क्लेश हारिन् सुकीर्ते घोरात् कष्टात् नमस्ते त्वन्नो माता त्वम् पितातोऽधिपस्त्वम् योगक्षेमकृत् सद्गुरुस्त्वम् त्वम् सर्वस्व प्रभो विश्वमूर्ते घोरात् कष्टा उद्धरास्मान्नमस्ते पापम् तापम् व्याधिमाधिञ्च दैन्यम् भीतिम् क्लेशम् त्वम् हराशुत्वदन्यम् त्रातारण्यो वीक्ष ईशास्तजूर्ते घोरात् कष्टान् नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वम् शरण्योकहर्ता पूर्वात्रेयानुग्रहम् पूर्णराते घोरात् कष्टान् नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिम् सत्सङ्गाप्तिम् देही भुक्तिम् च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टान् उदरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् यः पठेत् प्रयते भक्त्या स श्रीदत्त प्रियो भवेत् इति श्री परमपूज्य वासुदेवानंद सरस्वती विरचित श्री घोर कष्टोद्धस्तोत्र अवधूत चिंतन श्री गुरुदेव दत्त आपल्याला जर ही पोस्ट आवडली असेल तर कमेंटमध्ये श्री स्वामी समर्थ लिहायला विसरू नका चॅनलला लाईक करा शेअर करा आणि सबस्क्राईब जरूर करा